श्रीमन्नारायण जय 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 श्रीमन्नारायण। श्री विष्णु सहस्रनाम स्तोत्रम। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्वस्विरदवक्राध्या पारिषद्या परिष्यतं विघ्नं निघ्नन्ति सततं विक्षसेनन्तमाश्रये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे। ओम नमो विष्णवे प्रभ विष्णवे। श्री वैशम्पायनोवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषिता। युधिष्ठिरोवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपं रुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्मोवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यन् च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं सवेरच्चन्नरः सदा। परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु भावभयावहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। विष्णोर्नाम सहस्रस्य वेदव्यासो महान् ऋषिः चन्दोनुसृप्तदा देवो भगवान् देवकी सुतः। अमृतां सुप्तवो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य सान्तर्ये विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्री विष्णोः दिव्यसहस्रनाम स्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः। श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां सोद्भवो भानुरिति बीजं देवकी नन्दन सृष्टेति शक्तिः उद्भवः क्षोभणो देवैति परमो मन्त्रः शङ्ख बृन्नन्दकी चक्रीति कीलकं शाङ्गदन्वा गदाधरैश्चस्त्रं रथाङ्गपाणिरक्षोभ्यैति नेत्रं त्रिसामा सोमगस्वामेति कवचम् आनन्दं परब्रह्मे
जयति योनिः ऋतुः सुदर्शन कालति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णु कैङ्कर्यरूपे श्रीसहस्रनाम जपे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाक्लुप्तासनस्तस्फटिकमन्निभैः मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादर्नैर्नगदासिङ्गपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोद्यौ मुखमपि दहनौ यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरकगघो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् हरिः ओम् विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधाना पुरुषेश्वरः नारसिंहः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्ताणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूशम्भुरादित्यः पुष्कराक्षो महाश्वनः अनादिनिधनो दाता विदाता दातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुष्कष्ट स्थविष्टस्थविरो ध्रुवः अग्राह्य शाश्वतकृष्णो लोहिताक्षप्रचर्दनः प्रभूतश्रिककुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वातिरच्युतः पुरुषाकपिरमेयात्मा सर्वयोगविनुसृतः वसुरुनाश्रित्य समात्मा समितः समः अमोघ पुण्डरीकाक्ष वृषकर्मा वृषाकृतिः रुद्रो बहुशिरो बभ्रू विश्वयोनि शुचिस्रवाः अमृत शाश्वतस्तानो वरारोहो महातपाः सर्वगः सर्वविद्वानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः अध्यक्ष राज्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्योः चतुर्धंश चतुर्भुजः भोजनं भोक्ता सहिष्णु जगदादिजः अनगोविज योजयता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघ सृचिरूर्जितः अतीन्द्र संग्रह सर्गो
धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः बुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देशतु श्रीमान् अमेयात्मा महादृग् महेश्वासो महीभक्ता श्रीनिवास सदांगतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचित्त मनोहंस सुवर्णो भुजगोत्तमः हिरण्यनाभस्तुतपा पद्मनाभ प्रजापतिः मृत्यो सर्वदृक्सिंह सन्धातो सन्धिमः स्थिर अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सच्च सच्च पराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुधारदीः अग्रनीङ्गामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धः विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा समृत संप्रमर्दनः असंवर्तको वह्निनि अनिलो धरणीधरः सुप्रप्रसादं प्रसन्नात्मा विश्वभृग्विश्वभृगुः सत्कार्त सत्कृत साधु जाह्नो नारायणो नरः मे आत्मा विशिष्ट शिष्ट पृच्छुचिः सिद्धार्थ सिद्ध संकल्पः सिद्धिद सिद्धि साधनः वृषा हि वृषभो विष्णुः वृषपर्व वृषोदरः वर्धनो वर्तमानश्च विविक्तश्रुति सागरः सुभजो दुर्धरो आग्मे महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः सुरेश्वरः औषधं जगतस्वेतु सत्यधर्म पराक्रमः భూతభవ్య భవన్నాడు పావనో నిర కామ కామకృత్ కాంత కామప్రభ ప్రభు आदिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपस्य सहस्रजितनन्तजित् विशिष्टश्रेष्ठः शिखण्डीमंशो वृषभाम् क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रदितः प्राणः प्राणदो वासवानुजः अपां निधिरमधिष्ठानमप्रमत्तः प्रतिष्ठतः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवो पुरन्दरः अशोकस्तारणस्तारः सूरः सौरिजनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षा पद्मगर्भश्रीर्भृत् महर्दिरुद्धो रुद्धात्मा महाक्षो गरुडध्वज असुर सर्वो भीमः समयज्ञो हवीर्हरिः सर्वलक्षणलक्ष्मीवान् समितिञ्जयः पविक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवानुमितासिनः उद्भवः क्षोभणो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धि परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवप्रुदुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुसुदर्शनकाल परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्धो नर्धो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्टो भूधर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीयनः यज्ञैत्यो महेज्यस्य कतसत्रं सताङ्गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृतस्य मुखः सूक्ष्मः सुगेशः सुपदसृहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणा
स्वापनः स्वाशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भधनेश्वरः धर्मकृद्धर्मी सरमक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गतस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतवृद्धोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमः पुरुजित् पुरुषोत्तमः विनयोजयः सत्यसन्धो दासर्हः सात्वतां पतिः जीवो विनयितः साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्षः सभायोजिता नित्यः प्रमोदनः आनन्दो नन्दनो नन्दः नन्दः सत्यधर्मादिक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपदिः त्रिपदस्विदसाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्योगवीरो गहनो गुप्तश्चक्रगदाग्रजः वेदास्वाङ्गोचितः कृष्णो दृढसङ्कर्षणोचितः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली अरायुधः आदित्यो ज्योतिरादित्यैष्णोज्योतिसत्तमः सुधन्वा कण्डपरशुः दारुणो द्रविणप्रदः दिविसृक् सर्वदृक्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगस्सामा निर्वाणं भेषजं विशक् सन्न्यासकृचमस्सान्तो निष्ठा शान्तिपरायणः सुधाङ्गस्सान्तिदस्पष्ट कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेपसाक्षमुकुत्सिवः श्रीवत्सवक्ष श्रीवास श्रीपति श्रीमतांवरः श्रीधः श्रीश श्रीनिवास श्रीनिधि श्रीविभावरः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वच्छसङ्गसदानन्दो नन्दिर्ज्योतिगणेश्वर विदितात्मा विधेयात्मा सत्कीर्तिञ्चिन्न संशय उदीर्ण सर्वसस्यश्रूरणि सस्सास्वतस्थिर भूषयो भूषणो भूति विशोकशोकनाशन अच्छिष्मानुचितकुम्भो विशुद्धात्मा विशोदनः अनिरुद्धो प्रजनः प्रद्युम्नो मितविक्रमः कालनेमिः वीरशूरः शौर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशवः केशवः केशिः हरि कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देशकु विष्णु वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मण्यो ब्राह्मणप्रियः महाब्रह्मो महाकर्म महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाकविः स्तव्यप्रिय स्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णा पूरयिता पुण्य पुण्यकीर्तिरनामयः मनोजगस्थितकरो वसुदेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वस्मनाहनिः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठा सन्निवासस्सु यामुनः भूतावासो वासुदेवः सर्वासु निलयो निलः दर्पः दर्पदो दृप्तो दुर्धरोदपराजितः विश्वमूर्तिर्महामूर्तिः दीप्तिमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सतमूर्तिः सताननः एकोनैक स्तुवः कः किं यत्त्वपमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णः हेमाङ्गो पराङ्गश्चन्द्राङ्गदी विरः विष्णुसूर्यो
घृतासि अत्रचलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेघचूधन्यः सत्यमेधाधराधरः तेजोषोदितिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकः शृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेद विवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमद्दुर्गाः दुरावासो दुरारिहः शुभांगो लोकसारङ्गं सुतन्तुस्तन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजस निःशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागेश्वरेश्वरः महाहरो महागर्तो महाभूतो महानिधि कुन्द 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 पर्जन्यो पावनो निरः अमृतं सोमसोपो सर्वतो मुखः सुलभस्सुरतसिद्ध चतुर्जिश्चत्रसापनः नग्रोदो दुम्बरो श्राणोरान्ध्रनिषूदनः सहस्रादि सप्तदिनः सप्तेन सप्तवाहन अमूर्तिगणगोचिन्तो भयकृद्भयनाशनम् अणद्बृहकृशस्थूलो गुणभुर्निर्गुणो महान् अधृतस्वधृतस्वास्थ्यः प्राक्वंशो वंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामदः आश्रमं श्रमणक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितसर्पसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियारोहः प्रियकृत्प्रीतिवर्धनः विहाय सहतिर्ज्योतिः सुरुचिर्हुतभुग्विभू रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तभूतभुग्भोक्ता सुखदो नैकदोऽग्रजः अनिर्भिन्नः सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलव्ययः स्वस्ति दस्वस्ति कृस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः कुण्डली चक्री विक्रमोजितशासनः शब्दातिः शब्दसः शिशिरा सर्वरीकरः अक्रूरप्येसलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतवयः पुण्यश्रवणकीर्तनः कारणो दुष्कृतिः पुण्यो दुष्प्रनाशनः वीरः रक्षणसन्तो जीवनः पर्यवर्तितः अनन्तरूपोऽनन्त श्रीः युतमन्यर्भयपः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादि भूर्भवो लक्ष्मी शिबिरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आदानजनयो दाता पुष्पहासा प्रजागरः ओद्भगः सत्पदाचार प्राणद प्रणवपणः प्रमाणं प्राणनिलयः प्राणधृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तार सविता पप्रतामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैगानः सामगायनः देवकीनन्दनस्पष्टाक्षीति सत्पापनाशनः शङ्खबृन्नन्दकी चक्रे सारङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खबृन्नन्दकी चक्रे सारङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुधो नमः वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णु वासुदेवोऽभिरक्षतु वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णु
वासुदेवो विरक्षतु। इतीदं कीर्तनीयस्स केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम्। य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धः स्यात् शूद्रः सुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम्। भक्तिमान्य सदोत्ताय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। यः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। दुर्गाम्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते। मदीयाना शक्ता भक्ति समन्विता विद्यता तु सुखं शान्ति श्रुतिकी श्रुतिकीर्तिभिः। न क्रोधो न च मात्सर्यं न लोभो नाम सुधामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। नक्षत्रं कं दिशो वर्गहोदधिः वासुदेवस्य लीलानि काले महात्मा। ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वसे वर्ततेदं कृष्णस्य सचराचरम्। इंद्रियाणि मनोबुद्धिं सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्यां क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानामाचारः प्रथमं परिकल्प्यते आचारप्रभो धर्मो धर्मस्य प्रवृच्युतः। ऋषपितरो देवा महाभूतानि धातवः जंगमा जंगमं वेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तदा सांख्यं विद्या शिल्पादि कर्म च वेदशास्त्राणि विज्ञानम् एतत्सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् इच्छेत् पठेद्यः पुरुषः श्रेयः प्राप्तं सुखानि च। विश्वेश्वरवदं देवं जगतं ब्रह्मव्ययं वदन्ति ये पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवम्। ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानां मद्भक्तानां त्राता भजनार्दन। भगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशय ॐ नम इति। व्यास उवाच भाषणात् वासुदेवस्य वासुदन्ते जगत्प्रियं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। पार्वत्युवाच केनोपायेन रघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डिते नित्यं सोतुमिच्छाम्यहं प्रभो। निस्सर्वाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन ओं नमः इति। ब्रह्मोवाच
नमोऽस्तु अनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। श्रीसहस्रकोटियुगधारिणे नम इति। संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीरीजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। श्री भगवान् उवाच अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च श्रुतं धर्म संस्थापनार्थाय संभवामि युगे युगे। आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रम् विमुक्तदुःखाः सुखिनो भवन्ति। तदक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। इति श्रीमहाभारते शतसहस्रिकायां संहितायां वयासिक्याम् अनुशासनिकपर्वणि मोक्षधर्म श्रीभीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्तीर्थसहस्रनामस्तोत्रं वाम 450-अधिक-द्विशततमोऽध्यायः। ओं तत्सत्। सर्वं श्रीकृष्णार्पणमस्तु।